श्रीगुरुभ्यो नमः। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवेन मुभमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सेदसादनम् प्रणो देवी सरस्वती वाचेभिर्वाचिनीपते दीनामभित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः। हरिः ॐ भ्रातरग्निं भ्रातरिन्द्रगुं हवामहे भ्रातर्मित्रावरुणः भ्रातरश्विनः भ्रातर्जितं भूषणं ब्रह्मणस्पतिं भ्रातर्जितभगमुग्रगुं हुवेम भ्रातः सोममुदरुद्रगुं हुवेम अयं पुत्रमतिथेर्ह्यो विधर्थात् आर्द्रश्चिद्ध्यं मन्यमानस्तुरश्चित् राजाचिद्ध्यं भगं भट्टेभ्यः भगप्रणेधर्भगः सत्यराजः भगेमान्धियमुतपतन्नः भगप्रणो जनयुगो विरश्वैः भगप्रर्वन्तस्यामः उदयदानीं भगवन्तस्यामः उत प्रबुद्धोत मध्येन्नः उतोदिता भगवन् सूर्यश्च वयं देवानागुं सुमतौष्यामः भग एव भगवागुमस्तु देवाः तेन भयं भगवन्तस्यामः तुं त्वा भगः सर्वहित्यो हवीमे क्षणो भगपुरहेताववेह समद्भरा योषसो नमन्थ दधिग्रावे वशुचये भथाय अर्वाचेर्नं वसुमिधं वहन्नः रसमिवाश्वाभाजिनः वहन्तुर्अश्वावतेर्गौमतेर्नौषासः वीरमतेर्सदमुच्छन्तु भद्राः दर्थं दुहानागं विश्वतः प्रवीणाः यूयं पादस्वस्तिभिः सदा नः व्योमा आग्नेर्भागिरगुं सन्तमता भागं शुकीर्षते अभागमग्नेतं कुरु मामग्नेर्भागिनं कुरु। ॐ योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवते चन्द्रमा वापां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते अग्निर्वापामायतनम् आयतनवान् भवते यो अग्निरायतनं वेद आयतनवान् भवते आपो वाग्निरायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते वायुर्वापामायतनम् आयतनवान् भवते यो वायोरायतनं वेद आयतनवान् भवते आपो वै वायोरायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते असो वै तपन्नपामायतनम् आयतनवान् भवते योमुष्यतपदायतनं वेद आयतनवान् भवते आपो वा अमुष्यतपदायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते वायुर्वापामायतनम् आयतनवान् भवते यो वायोरायतनं वेद आयतनवान् भवते आपो वै वायोरायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते चन्द्रमा वापामायतनम् आयतनवान् भवते यश्चन्द्रमसायतनं वेद आयतनवान् भवते आपो वै चन्द्रमसायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते
नक्षत्राणि वापामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वापामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योऽप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठते राजाधिराजाय प्रसीयसाहिने नमो भयं वै श्रवणाय कुर्महे तमे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातो कुबेराय वै श्रवणाय महाराजाय नमः ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ॐ न कर्मणा न प्रजया धनेन त्यागेनैकेऽमृतत्वमानसो हरेण निहितं गुहायां बिभ्राजते तत्करयो विशन्ते वेदान्तविज्ञानसुनिश्चितार्थासन्न्यासयोगात् जरयः शुद्धसत्त्वाः ये ब्रह्मलोके पुपरान्तकाले परामृतात् परिमुच्यन्ते सर्वे सखरं विभावं परमेश्वभूतं यत्पुण्डरीकं गुणवत्यसघ्यस्थं तत्रापि सघ्रं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यं यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य परस्य महेश्वरः ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावनीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः स्वस्ति प्रजाभ्यां परिपालयन्त्यां न्यायेन मार्गेण महीं महीषाः गो ब्राह्मणेभ्यः शुभमस्तु नित्यम् समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु ॐ शान्ति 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 जय जय गजानना गणनाथाय जय गजानना गणनाथाय जय गजानना गणनाथा जय गजानना गणनाथ गौरी नंदन हे गणनाथा गौरी नंदन हे गणनाथा जय जय गजानना गणनाथा
ओम नमः शिवाय नमो नारायण ओम नमः शिवाय नमो नारायण ओम नमः शिवाय नमो श्री हरि कृष्ण नारायण गोपाल गुरुवायुर श्री हरि कृष्ण नारायण गोपाल गुरुवायुर श्री हरि कृष्ण नारायण गोपाल गुरुवायुर श्री हरि कृष्ण नारायण गोपाल वृंदमाधव मुरलीधरी नारायण गोपाल मुरलीधरी नारायण गोपाल नारायण गोपाल
भजो राम सत्य साई राम सत्य साई राम भजो राम सत्य साई राम सत्य साई राम भजो भजो श्याम साई घनश्याम भजो भजो श्याम साई घनश्याम भजो राम सत्य साई राम राम सत्य साई राम कलियुग के अवतार नारायण हरि नारायण हरि नारायण वेद पारायण नारायण हरि नारायण हरि नारायण वेद पारायण नारायण
सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की।